श्रीगणेशाय नमः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिर्देवता ऋणमोचनार्थे जपे विनियोगः। ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। महागणपतिं देवं महासत्यं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेद् ऋणहरस्तोत्रं प्रातःकाले शुचिर्नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। इति श्रीब्रह्माण्डपुराणे ऋणमोचन महागणपतिस्तोत्रं सम्पूर्णम्।